शनिस्तोत्रम्। श्री गणेशाय नमः। अस्य श्री शनैश्वर स्तोत्र मंत्रस्य दशरथ ऋषिः शनैश्वरो देवता त्रिष्टुप् छन्दः शनैश्वर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रु कृष्णः शनि पिङ्गलमन्दसौरी नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषा गणेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैमाश गुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रै निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयं भूर्भुवनस्त्रयस्य त्राता हरिः संहरते पिनाकी एकस्त्रिधा ऋग्यजुस्साममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः पठति प्रभाते नित्यं सुपुत्रै पशुबान्धवैश्च पठेच्च सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं परसः। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनेश्वरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्वरकृता पीडा न कदाचित् भविष्यति इति श्री दशरथ प्रोक्तं श्री शनैश्वर स्तोत्रं सम्पूर्णम्।